यथावते सत्त्वनां पतये नमो नमः। ओम नमः सहमानाय निव्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने तेनानां पतये नमो नमो निषङ्गिने श्रुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचराजारण्यानां पतये नमो नमः शृगादिभ्यो दिगागुंसद्भ्यो मुष्णतां पतये नमो नमः असिमद्भ्यो रक्तञ्जरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वादिभ्यश्च वो नमो नमः आधन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमः अस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शिष्टद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। ओम नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्तृगुंहतेभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्तपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रतिभ्यो रतेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः पक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुवृद्भ्यो जन्मकृद्भ्यश्च वो नमो नमः मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः। ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो रुद्राय च समृद्ध्वने च नमो च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः श्रोदस्याय च द्वीत्याय च। ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्धियाय च नमः स्वाभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरताय च नमः शूराय च वभिन्दते च नमो वर्मिने च वरोधिने च नमो भिल्मिने च कवचिने च नमः शुताय च सुतसेनाय च। ओम नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुद्धिमते च नमस्तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ऐद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च। ओम नमो हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थ्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च। ओम नमः इरिण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमः गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च कक्वरेष्ठाय च नमो
तदय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय चोलप्याय च नमः ऊर्म्याय च शूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमः पगुरमानाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमो बह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विच्छिन्वक्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवक्केभ्यः द्रावे अंधसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभर्मारोमो येषां किञ्चनाममत याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्धिने शयद्वीराय नमसा विदेवते श्रीयद्वीराय प्रभरामहे मतिं यदा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरौ मृडानो रुद्रोत नो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्चञ्चयोष्टमनुरायजे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्ष्यन्तमुतमान उक्षितं मानो पदे पितरं मोदमातरं प्रियामानस्तनवः रुद्ररीर्षः मानस्तोके तनजयमान आयुषिमानो घोषमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितोऽवधीर्हविष्मन्तो नमसा विधेमते आरात्ते घोग्न उत पूरुषग्ने क्षयद्वीराय सुम्नभस्मेते अस्तु रक्षाचनो अधिच देव ब्रूह्यदाचन शर्म यच्छद्विपरः स्तुहिश्रुतं गर्गसदं युवानं मृगं न भीममुपहद्नमुग्रं मृडाचरित्रे रुद्रस्तवारो अन्यन्ते अस्मन्निव बन्धु सेनाः हरिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य धुर्मदिरगायोः अवस्थिरामगवध्यस्तनुष्वमेश्वस्तोकायतनजाय मृडय मेढुष्टम शिवतमा शिवो न सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहिता नमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतयोऽन्यामस्मिन्निव पन्तुताः सहस्राणि सहस्रदा बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि धन्मसि परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य धर्मदिरगायोः अवस्थिरामगवध्यस्तनुष्वमेध्वस्तोकायतनजाय मृडय मेढुष्टम शिवतमा शिवो न सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहिता नमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतयोऽन्यामस्मन्निव पन्तुताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु